Chapter 9, shloka 23. येऽप्यन्यदेवता भक्ताः। येऽप्यन्यदेवता भक्ताः। येऽप्यन्यदेवता भक्ताः। यजन्ते श्रद्धयान्विताः। यजन्ते श्रद्धयान्विताः। यजन्ते श्रद्धयान्विताः। येऽप्यन्यदेवता भक्ताः। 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 यजन्ते श्रद्धयान्विताः। तेऽपि मामेव कौन्तेय। तेऽपि मामेव कौन्तेय। तेऽपि मामेव कौन्तेय। यजन्त्यविधिपूर्वकम्। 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 तेऽपि मामेव कौन्तेय। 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 यजन्त्यविधिपूर्वकम्। येऽप्यन्यदेवता भक्ताः। यजन्ते श्रद्धयान्विताः। तेऽपि मामेव कौन्तेय। यजन्त्यविधिपूर्वकम्। Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.